अथ वज्रकवचम् प्रारम्भेत् ॐ दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः भालम् पात्वा चन्द्रमण्डलमध्यगः कूर्चं मनोमयः पातु हं क्षम् द्विदलपद्मभो ज्योतिरूपोक्षिणी पातु पातु शब्दात्मकश्रुति नासिकां पातु गन्धात्मा उकंपातु रसात्मकः जीवाम् वेदात्मकः पातु वे दन्तष्टो पातु धार्मिकः कपोलावत्रिभु पातु धार्म वात्वशेषं मयात्मवि स्वरात्मा षोडशारज्य स्थितस्वात्मा वता दगलं स्कन्दौ चन्द्रानुज पातु भुजो पातु कृतादिभो जत्रुणे शत्रुज जत्रु जत्रु पातु पातु का पाक्षस्थल द्वादशार काशार पद्मोमुदात्मक योगीश्वरे पादय हृदय स्थित पार्शे हरि पार्शवर्ति पा पार्शस्थित स्मृत हठ योगादीग्ञ कुी पा कृपा निधि डकारादी फात दशारसरसीरुहे नाभिस्थले वर्तमानो नाभिवन्यात्मकोऽवतु वह्नि तत्त्वमयो योगी रक्षतान्मणिपूरकम् कटिं कटिस्थब्रह्माण्ड वासुदेवात्मकोऽवतु वकारादिळकारान्त षट्पत्राम्बुजबोधकः जलतत्त्वमयो योगी स्वाधिष्ठानं ममावतु सिद्धासनसमासीन उरुसिद्धेश्वरोऽवतु वादिशान्तचतुष्पत्र सरोरुह निबोधकः मूलाधारं महीरूपो रूपो रक्षताद्वीर्यनिग्रही पुष्टं च सर्वतः पातु जानन्यस्तकराम्बुजः जङ्गे पात्व पात्वन्द्री तीर्थपावनः सर्वाङ्गं पातु सर्वात्मा रोमाण्यमवतु केशवः चर्म चर्माम्बरः पातु रक्तं भक्ति प्रियोवतु मांसम् मांसकरः पातु मज्जां मज्जात्मको वतु अस्ति निस्थिरधि पायान् वेदां वेद प्रपालयेत् शुक्रं सुखकरः पातु चित्तम् पातु दृढाकृतिः मनोबुद्धिमहङ्कारम् ऋषि केशात्मकोऽवतु कर्मेन्द्रियाणि पात्वीशा पातु ज्ञानेन्द्रियाण्यजः बन्धुन् बन्धुत्तमः पायाच्छत्रुभ्यः पातु शत्रुजित् गृहारामदनक्षेत्र पुत्रादि शङ्करोऽवतु भार्यां प्रकृतिवित् पश्वा पातु पश्वादीन् पातु शाङ्ग्रभूत् प्राणान् पातु वृथानज्ञो भक्षादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरो मम प्राच्या वीषहरः पातु पात्वाग्नेयाम् मखात्मक याम्याम् धर्मात्मकः पातु नैऋत्याम् सर्ववैरिवृत वराः पातु आरुण्याम् वायव्याम् प्राणदोवतु कौबेर्याम् धनदः पातु पात्वैशान्याम् महागुरुः ऊर्ध्वम् पातु महासिद्धा तत्वस्ता जटाधरा रक्षा हीनम तो यथास्थान रक्षा तयी मुनीश्वर माला मंत्र जप हृदयादी न्यास एक ते वज्र कवचम यह पटे शृणुयादपि वज्र का दत्तात्रेयो अहम् ब्रुवम त्यागी भोगी महायोगी सुखदुः विवर्जितः सर्वत्र सिद्धसङ्कल्पो जीवन्मुक्तोऽद्यवर्तते इति योगी दत्तात्रेयो दिगम्बरः दलादनोऽपि तज्जप्त्वा जीवन्मुक्तः स वर्तते भिल्लो दूरश्रवा नाम तदानीम् श्रुतवानिदम् सत्कृच्छ्रवणमात्रेण वज्रंगोबवदप्यसौ इेत वज्रकवच योगिनः श्रुत्वा शेषं शंभुमुखा पुनरप्याह पार्वती